हनुमत्कृत श्री सीताराम स्तोत्रम्। अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियां रघूनां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशमुद्भूतं सोमवंशमुद्भवां पुत्रं दशरथास्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं सतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदे गर्भोदिता स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्दनानादभुजामध्यं कुङ्कुमाद्रकुचस्थलीं चापलाङ्कृतहस्ताब्जं पादालङ्कृतपाणिकां शरणागतगोप्तारं प्राणिपादप्रसादिकां कालमेघनिभं रामं कार्तास्वरसमप्रभां दिव्यसिंहासनासीनं दिवस्त्रगवस्त्रभूषणाम् अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारो त्रैलोक्यगृहदम्पती इमो युवा प्रणम्याहं भजाम्यत्कृतार्थताम् अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्या सम्पदः सकलार्थदाः। एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदम् यः पठेत् प्रातरुत्थाय सर्वान् कामान् वाप्नुयात् इति हनुमत्कृत सीताराम स्तोत्रं सम्पूर्णम्।